उच्यते। तर्हि पूर्वस्मिन् वर्गे उपदेशे जनुनासिक इत किं सूत्रं पठितमस्ति? उपदेशे जनुनासिक इत। उपदेशे जनुनासिक इत अस्य सूत्रस्य कः अर्थः पठितः? उपदेशे यः अनुनासिकः अच् सः इत्संज्ञः भवति। किं पठितमासीत्? उपदेशे अनुनासिकः अच् इत्संज्ञः स्यात् इत्यर्थः अस्माभिः पठितः। उपदेशे इत्यस्य कः अर्थः पठितः? आद्योच्चारणम्। तदनन्तरम् अस्य सूत्रस्य परिष्कृतः अर्थः अस्माभिः कृतः आसीत् आद्योच्चारणविषयः। आद्योच्चारणविषयः अनुनासिकः अच् इत्संज्ञः भवति। आद्योच्चारणविषयः अनुनासिकः अच् इत्संज्ञः भवति। आद्योच्चारण विषयः इत्यस्य किं तात्पर्यं? यस्य वयम् उच्चारणं कुर्मः सः उच्चारणस्य विषयः भवति। यथा यं वयं पश्यामः, अहं भवन्तं पश्यामि, तस्मात् भवन्तः सर्वे अपि मदीयदर्शनविषयाः सन्ति। यथा जनः घटं पश्यति चेत् दर्शनविषयः कः भवति? घटः। पटं पश्यति चेत् दर्शनविषयः कः भवति? पटः। तथैव पुस्तकम् इच्छति चेत् इच्छाविषयः किं भवति? पुस्तकं। घटम् इच्छति चेत् इच्छाविषयः भवति घटः। तथैव यस्य उच्चारणं करोति, यस्य उच्चारणं करोति सः उच्चारणविषयः भवति। यस्य उच्चारणं करोति सः उच्चारणविषयः भवति। और यस्य आद्योच्चारणम् अस्ति सः आद्योच्चारणविषयः अस्ति। यथा लण् इति सूत्रम् अस्ति। किं सूत्रम् अस्ति? लण्। लण् इति सूत्रस्य आद्योच्चारणं कृतमस्ति। तस्मात् लण् इति सूत्रम् आद्योच्चारणविषयः अस्ति। लण् इति सूत्रम् इत्युक्ते लकारः, अकारः अथ च णकारः। लकारः अपि आद्योच्चारणविषयः अस्ति। ततः परं यः अकारः अस्ति सः अपि आद्योच्चारणविषयः अस्ति। ततः परं यः णकारः अस्ति सः अपि आद्योच्चारणविषयः अस्ति। अत्र किम् अस्ति? ल आ ण। अयं यः अकारः अस्ति सः अच् अस्ति न वा? अच् प्रत्याहारे अकारः आगच्छति। अनुनासिकः अस्ति न वा? एवम् इदं चिह्नम् अनुनासिकस्य चिह्नम् अस्ति। तस्मात् अनुनासिकः अस्ति न वा? पुनः आद्योच्चारणविषयः अस्ति न वा? सूत्रम् आद्योच्चारणविषयः भवति। तस्मात् आद्योच्चारणविषयः अथ च अनुनासिकः यः अच् भवति तस्य इत्संज्ञा भवति। एवं च लण् सूत्रे यः आकारः अस्ति तस्य इत्संज्ञा भवति। पुनः तस्य इत्संज्ञायाः फलं किम् अस्ति? रा प्रत्याहार सिद्धिः फलमस्ति। रा प्रत्याहारः सिद्ध्यति। रा प्रत्याहारे द्वौ वर्णौ आगच्छतः रा अथ च ला। रा प्रत्याहारः अस्ति। अस्मिन् प्रत्याहारे द्वौ वर्णौ आगच्छतः रा ला। इदम् अस्माभिः पूर्वस्मिन् वर्गे पठितम् आसीत्।
सिद्धांत कौमुदी अस्ति समेषां समीपे। भवतां समीपे नास्ति चेत् लघु कौमुदी अस्ति, तत्रैव उपदेशे जनुनासिकित् इति सूत्रम् उद्घाटयन्तु लघु कौमुद्याम्। अत्र पृष्ठसङ्ख्या 10। लघु सिद्धांत कौमुदी नास्ति तर्हि क्रयणं करोतु। अधुना एका समस्या अस्ति। कः अच् अनुनासिकः अस्ति, कः अच् अनुनासिकः नास्ति, अस्मिन् विषये एका समस्या अस्ति। यथा वेदेषु यदा श्रुतिः आसीत्, पुस्तकरूपेण यदा टङ्कणं नैव जातं, तदा तु तत्र अधुना वेदस्य पुस्तकानि पश्यन्तु, उदात्तस्य चिह्नं दत्तमस्ति, एवं उदात्तस्य चिह्नं न भवति, अनुदात्तस्य अधः चिह्नं भवति, स्वरितस्य एवं चिह्नं भवति। किन्तु यदा केवलम् उच्चारणपरम्परायामेव आसीत् तदानीं तु चिह्नं नैव आसीत्। अतः हस्तसञ्चालनेन एवं उदात्तस्य हस्तः उपरि गच्छति, अनुदात्तस्य हस्तः अधः गच्छति, स्वरितस्य हस्तः मध्ये तिष्ठति, एवं हस्तसङ्केतेन ज्ञायते स्म। अधुना उदात्तं वर्णं वदति, अधुना अनुदात्तं वर्णं वदति, अधुना स्वरितं वर्णं वदति। तदनन्तरं यदा पुस्तकानां टङ्कणं जातं चेत् चिह्नं दत्तमस्ति, तर्हि तत्र चिह्नं दृष्ट्वा ज्ञातुं शक्यते अयं वर्णः उदात्तः अस्ति, अयं वर्णः अनुदात्तः अस्ति, अयं वर्णः स्वरितः अस्ति। चिह्नेन ज्ञातुं शक्यते न वा? अधुना पुस्तकेषु वेदस्य यानि पुस्तकानि सन्ति तत्र समेषां स्वराणां चिह्नानि प्रदत्तानि सन्ति। तथैव यदा व्याकरणम् उच्चारणे एव आसीत्, पुस्तकरूपेण यदा ग्रन्थनं नैव जातं, तदा तु उच्चारणेन ज्ञायते स्म अयम् अनुनासिकः अस्ति, अयम् अनुनासिकः नास्ति। यदा पुस्तकरूपेण लेखनं जातं तत्र अनुनासिकस्य चिह्नानि न सन्ति। अयम् अच् अनुनासिकः अस्ति, अयम् अच् अनुनासिकः नास्ति, एवं चिह्नानि न प्रदत्तानि। अधुना छात्राः कथं ज्ञास्यन्ति अयम् अच् अनुनासिकः अस्ति, अयम् अच् अनुनासिकः नास्ति इति ज्ञानं कथं भविष्यति छात्राणाम्? इयम् एका समस्या अस्ति। अधुना येषां पुस्तकानां प्रकाशनं भवति तत्र अधुना चिह्नानि दत्तानि सन्ति, किन्तु लघुकौमुद्यां पश्यन्तु, सिद्धांत गीता प्रेस गोरखपुर लघुकौमुदी अस्ति, तत्र चिह्नादिकं दत्तं नास्ति। किन्तु अधुना व्याख्याग्रन्थाः ये सन्ति, एका भैमी व्याख्या अस्ति, तत्र पश्यन्तु, तत्र चिह्नानि दत्तानि सन्ति। किन्तु मध्यकाले चिह्नं नैव आसीत्। तस्मात् कथं ज्ञानं भवेत् छात्राणां यत् अयम् अच् अनुनासिकः अस्ति, अयम् अच् अनुनासिकः नास्ति। अनुनासिकः अच् अपि एवमेव लिखितः अस्ति, अननुनासिकः अच् अपि एवमेव लिखितः अस्ति। अधुना अयम् अनुनासिकः अस्ति, अयम् अनुनासिकः नास्ति इति कथं ज्ञातुं शक्यते? पुनः उच्चारणेन ज्ञातुं शक्यते, किन्तु तत्रापि अत्यल्पभेदः भवति। अतः यः सूक्ष्मदृष्ट्या उच्चारणं शृणोति सः कथञ्चित् ज्ञातुं शक्नोति। अथवा एवं चिन्तयन्तु, अयं कश्चित् अकारः अनुनासिकः अस्ति, किन्तु भवान् विस्मृतवान्, अनुनासिकम् उच्चारणं न कृतं। भवान् यं पाठितवान् सः अपि ज्ञातवान् अयम् अकारः अनुनासिकः नास्ति चेत् भ्रमः अपि भविष्यति। तस्मात् कः अच् अनुनासिकः अस्ति, कः अच् अनुनासिकः नास्ति, इयम् एका समस्या अस्ति। तस्याः समस्यायाः समाधानाय आचार्यः लिखति प्रतिज्ञानुनासिक्याः पाणिनीया। लघुकौमुद्यामपि इयं पङ्क्तिः अस्ति।
उपदेशे जनुनासिक इदं सूत्रं लघुकौमुद्याम् अच्सन्धि प्रकरणे अस्ति, तत्र इयं पंक्तिः अस्ति। प्रतिज्ञानुनासिक्याः पाणिनीया। प्रतिज्ञानुनासिक्याः पाणिनीया। किं तात्पर्यमस्य? तर्हि पाणिनीयाः इत्यस्य अर्थः अस्ति पाणिनि प्रभृति प्रोक्तवर्णाः। पाणिनीयाः इत्यस्य कः अर्थः अस्ति? पाणिनि प्रभृति प्रोक्त वर्णाः। पाणिनीयाः इत्यस्य अर्थः कः अस्ति? पाणिनि प्रभृति प्रोक्तवर्णाः। प्रभृति इत्यस्य अर्थः अस्ति आदि। पाणिन्यादि प्रोक्तवर्णाः। आदिपदेन केषां ग्रहणं कर्तव्यं? कात्यायनस्य पुनः पतञ्जलेः। तर्हि पाणिनि, कात्यायन, पतञ्जलि प्रोक्तवर्णाः। पाणिनीयाः इत्यस्य कः अर्थः अस्ति? पाणिनि, कात्यायन, पतञ्जलि प्रोक्तवर्णाः अथवा त्रिमुनि प्रोक्तवर्णाः एवमपि वक्तुं शक्यते। प्रतिज्ञानुनासिक्याः इत्यस्य अर्थः अस्ति प्रतिज्ञान विषयानुनासिक्यवन्तः। प्रतिज्ञान विषयानुनासिक्यवन्तः पाणिनि प्रभृति प्रोक्तवर्णाः। प्रतिज्ञानुनासिक्याः पाणिनीयाः इत्यस्य कः अर्थः? प्रतिज्ञान विषयानुनासिक्यवन्तः पाणिनि प्रभृति प्रोक्तवर्णाः। अधुना प्रतिज्ञान शब्दस्य अर्थः भवति व्यवहारः। प्रतिज्ञान शब्दस्य अर्थः कः? व्यवहारः। तर्हि पाणिनिना प्रोक्तः यः वर्णः अस्ति सः अनुनासिकः अस्ति न वा? इदं पाणिनेः व्यवहारेण ज्ञेयम्। प्रतिज्ञान विषय इत्युक्ते व्यवहार विषय। व्यवहारेण ज्ञातुं शक्यते यत् अयं वर्णः अनुनासिकः अस्ति, अयं वर्णः अनुनासिकः नास्ति इति आचार्यस्य व्यवहारेण ज्ञातुं शक्यते, आचार्यस्य प्रयोगेण ज्ञातुं शक्यते।
कथं ज्ञातुं शक्यते तर्हि पश्यन्तु। उपदेशे जनुनासिक इति सूत्रं पठ्यते न वा? अस्मिन्नेव सूत्रे एकः शब्दः अस्ति अनुनासिकः। कः शब्दः अस्ति? अनुनासिकः। एवं शब्दः अस्ति न वा? अनुनासिकः इति प्रयोगः भगवता पाणिनिना कृतः अस्ति। अनुनासिकः इत्यत्र का विभक्तिः अस्ति? प्रथमा विभक्तिः अस्ति, तस्याः एकवचनम् अस्ति सु। तर्हि अनुनासिक शब्दात् सुप्रत्ययः आगच्छति। अनुनासिक सु। सु इत्यत्र यः उकारः अस्ति तस्य इत्संज्ञा भवति, लोपः भवति। पुनः सा इत्यस्य स्थाने रु आदेशः भवति, तेन अनुनासिक रु। पुनः रोः इत्यत्र यः उकारः अस्ति तस्य इत्संज्ञा लोपः भवति, पुनः विसर्गः भवति, तेन अनुनासिकः इति शब्दः सिद्ध्यते। अत्रैव पश्यन्तु, उकारस्य सु इत्यत्र यः उकारः अस्ति तस्य यदि इत्संज्ञा न स्यात् तर्हि तस्य स्थाने रु न स्यात्। सकारस्य पदान्तस्य सकारस्य स्थाने रु भवति। उकारः गच्छति चेत् सकारः पदान्तः भवति, तस्य स्थाने रु भवति। पुनः रोः इत्यत्र उकारः गच्छति, तदनन्तरमेव तस्य स्थाने विसर्गः सम्भवति। यदि उकारः न गमिष्यति तर्हि रु अपि न भविष्यति, विसर्गौ अपि न भविष्यति। किन्तु आचार्येण प्रयोगे विसर्गः प्रदत्तः अस्ति। तेन अस्माभिः किं कल्पनीयं? सु इत्यत्र यः उकारः अस्ति तस्यापि इत्संज्ञा भवति, लोपः भवति। रु इत्यत्र यः उकारः अस्ति तस्यापि इत्संज्ञा भवति, लोपः भवति। अधुना सु उकारस्य इत्संज्ञा कदा भविष्यति? यदा सः अनुनासिकः भवेत्। कारणम् उपदेशे जनुनासिक इति सूत्रं वदति, आद्योच्चारण विषयः यः अनुनासिकः अच अस्ति तस्यैव इत्संज्ञा भवति। यदि सु इत्यत्र उकारः अनुनासिकः न स्यात् तर्हि इत्संज्ञा न स्यात्। यदि तस्य इत्संज्ञा न स्यात् तर्हि अनुनासिकः इति प्रयोगस्यापि सिद्धिः न स्यात्। किन्तु आचार्येण अनुनासिकः इति प्रयोगः कृतः। तेन अस्माभिः इदं कल्पनीयं यत् अत्र यः उकारः अस्ति सः अपि अनुनासिकः अस्ति, अत्र यः उकारः अस्ति सः अपि अनुनासिकः अस्ति। अतः अधुना पुस्तकेषु एवं लिखितम् अस्ति। तर्हि तेषां कार्येण ज्ञातं न वा? अतः प्रतिज्ञान विषय नाम व्यवहारेण अयं पाणिनिना यः वर्णः प्रोक्तः अस्ति सः अनुनासिकः अस्ति अथवा नास्ति इति तेषामेव व्यवहारेण ज्ञातुं शक्यते। भवान् यदि चिन्तनं करोति चेत् ज्ञातुं शक्नोति अयम् अनुनासिकः अस्ति, अयम् अनुनासिकः नास्ति। सर्वत्रैव तैः तथा प्रयोगाः कृताः सन्ति। सन्देहाः भविष्यन्ति, किन्तु तेषां व्यवहारेण समेषां सन्देहानां निराकरणं सम्भवति। अनन्तरं भवान् निश्चयं कर्तुं शक्नोति अयम् अच अनुनासिकः अस्ति, अयम् अच अनुनासिकः नास्ति। तस्मात् चिह्नं नास्ति, चिह्नेन विना कथं ज्ञातुं शक्नुमः? तर्हि आचार्यस्य व्यवहारेण ज्ञातुं शक्नुमः। आचार्यस्य व्यवहारेण ज्ञातुं शक्नुमः। अधुना पश्यन्तु, प्रथमा एकवचनमपि सु अस्ति, पुनः सप्तमी बहुवचनमपि किम् अस्ति? सुप्। सुप् इत्यत्र यः उकारः अस्ति सः अनुनासिकः नास्ति। कुतः? आचार्यस्य प्रयोगः अस्ति काल समय बेलासु, एवं प्रयोगः कृतः। यदि सप्तमी बहुवचनं यदस्ति सुप्,
तस्य यदि उकारः इत्संज्ञा स्यात् तर्हि कालसमय बेलासु इति प्रयोगः न स्यात्। कालसमय बेलाः इति प्रयोगः स्यात्। अतः तैः यत्र यत्र अचाम् उच्चारणं कृतमस्ति सः अच अनुनासिकः अस्ति अथवा नास्ति इति तेषामेव व्यवहारेण ज्ञातुं शक्यते। अन्यस्य कस्यापि उपायस्य आवश्यकता नास्ति। अथवा परंपरया ज्ञातुं शक्यते। कश्चित् आचार्यः भवन्तं पाठयिष्यति, सः वदिष्यति अयम् अनुनासिकः अस्ति, अयम् अनुनासिकः नास्ति इति भवन्तं पाठयिष्यति। भवान् अपरं छात्रं पाठयिष्यति, भवान् तं बोधयिष्यति अत्र अयम् अकारः अनुनासिकः अस्ति, अयम् इकारः अनुनासिकः अस्ति, सः अपरं पाठयिष्यति। एवं परंपरया अपि ज्ञातुं शक्यते। तर्हि कः पाणिनि प्रभृति प्रोक्तः वर्णः अनुनासिकः अस्ति अथवा नास्ति इति कथं ज्ञातुं शक्यते? तर्हि परंपरया ज्ञातुं शक्यते। यदि तत्र संदेहाः सन्ति चेत् तेषां व्यवहारेण निर्णयः कर्तुं शक्यते। तस्मात् क्लेशः नास्ति। चिह्नाभावेपि अनुनासिकस्य ज्ञानं तेषामेव व्यवहारेण संभवति। तर्हि प्रतिज्ञानुनासिक्याः पाणनीयाः इत्यस्य कः अर्थः? प्रतिज्ञान विषयानुनासिक्यवन्तः पाणिनि प्रभृति प्रोक्त वर्णाः। यथा सः पीताम्बरवान् अस्ति, पीतमंबरं स्वीकृतमस्ति, सः पीताम्बरवान् अस्ति, कश्चित् श्वेताम्बरवान् अस्ति। तथैव लणसूत्रस्य यः आकारः अस्ति सः अनुनासिक्यवान् अस्ति, नाम अनुनासिकः अस्ति। अनुनासिकः अस्ति न वा? अनुनासिकः इत्यस्यैव स्थाने मया वक्तुं शक्यते आनुनासिक्यवान्। घटः इति वदन्तु अथवा घटत्ववान् इति वदन्तु। तथैव लणसूत्रस्य आकारः कीदृशः अस्ति? अनुनासिकः अस्ति। तस्य सः अनुनासिकः अस्ति इति कथं ज्ञायते? व्यवहारेण ज्ञायते, आचार्यस्य व्यवहारेण ज्ञायते। तस्मात् लणसूत्रस्य अकारे यद् आनुनासिक्यम् अस्ति तद् व्यवहारेण ज्ञातुं शक्यते। ठीक है? पाणिनि प्रभृति प्रोक्त वर्णानां यद् आनुनासिक्यम् अस्ति तस्य ज्ञानं व्यवहारेण तेषामेव व्यवहारेण भविष्यति अथवा आचार्य परंपरया भवति। ठीक है? तर्हि प्रतिज्ञान विषयानुनासिक्यवन्तः पाणिनि प्रभृति प्रोक्त वर्णाः। भवान् पीताम्बरवान् अस्ति, तर्हि इदं मया कथं ज्ञातुं शक्यते? दृष्ट्वा ज्ञातुं शक्यते। तर्हि अस्य पीताम्बरत्वं दर्शन ज्ञान विषयभूतम् अस्ति। दर्शनेन ज्ञातुं शक्यते अयं पीताम्बरवान् अस्ति, अयं श्यामाम्बरवान् अस्ति, सः रक्ताम्बरवान् अस्ति इति कथं ज्ञातुं शक्यते? दर्शनेन ज्ञातुं शक्यते। तथैव पाणिनि प्रभृति प्रोक्त वर्णे अनुनासिकत्वम् अस्ति न वा इति कथं ज्ञातुं शक्यते? तेषां व्यवहारेण ज्ञातुं शक्यते, तेषां कथनेन ज्ञातुं शक्यते। न शक्यते। स्वयं करिष्यति चेत् अव्यवस्था भविष्यति। अतः पाणिनि प्रभृति प्रोक्त वर्णेषु अथवा पाणिनि प्रभृति प्रोक्त वर्णाः अनुनासिकाः सन्ति अथवा अनुनासिकाः न सन्ति इति कथं ज्ञातुं शक्यते? तेषामेव व्यवहारेण ज्ञातुं शक्यते। तो प्रतिज्ञान विषय इत्यस्य अर्थः अस्ति व्यवहार विषय। अनुनासिकत्वं यदस्ति तद् व्यवहारस्य विषयः अस्ति।
तस्मात् व्यवहारेण ज्ञातुं शक्यते अयम् अनुनासिकः अस्ति अथवा अयम् अनुनासिकः नास्ति। अथवा परंपरा प्रचलति, परंपरया ज्ञातुं शक्यते। अहं यदा पठितवान् तदा मम आचार्यः उक्तवान् लणसूत्रस्य यः आकारः अस्ति सः अनुनासिकः अस्ति। अहम् अधुना भवन्तम् उक्तवान् यत् लणसूत्रस्य आकारः अनुनासिकः अस्ति। भवन्तः यदि परं पाठयन्ति तर्हि भवन्तः तान् छात्रान् वदन्तु चेत् ते ज्ञास्यन्ति। अतः व्यवहारेण कथनेन परंपरया वा ज्ञातुं शक्यते कः वर्णः अनुनासिकः अस्ति, कः वर्णः अनुनासिकः नास्ति। सन्देहाः सन्ति चेत् तेषां निवृत्तिः तेषामेव प्रयोगेण सम्भवति। तस्मात् चिह्नाभावेपि ज्ञाने कश्चित् क्लेशः नास्ति। तर्हि पाणिनि प्रभृति प्रोक्त वर्णाः कीदृशाः सन्ति? प्रतिज्ञान विषयानुनासिक्यवन्तः सन्ति। अतः प्रतिज्ञानेन, प्रतिज्ञानेन नाम व्यवहारेण ज्ञातुं शक्यते कः वर्णः अनुनासिकः अस्ति, कः वर्णः अनुनासिकः नास्ति। यथा रूपं दर्शनेन ज्ञातुं शक्यते। अस्य वस्त्रस्य पीतं रूपम् अस्ति, अस्य वस्त्रस्य काषाय रूपम् अस्ति, अस्य वस्त्रस्य श्वेतं रूपम् अस्ति इति कथं ज्ञातुं शक्यते? स्पर्शेन तु ज्ञातुं न शक्यते। कारणं रूपं दर्शनस्य विषयः अस्ति। तस्मात् दर्शनेनैव ज्ञातुं शक्यते। तथैव पाणिनि प्रभृति प्रोक्त वर्णानाम् अनुनासिकत्वं व्यवहारस्य विषयः अस्ति, प्रयोगस्य विषयः अस्ति। तस्मात् तेषां प्रयोगेणैव ज्ञातुं शक्यते यत् अयम् अनुनासिकः अस्ति अथवा नास्ति। अतः तस्मिन् काले चिह्नं न दत्तं, किन्तु अधुना येषां ग्रन्थानां प्रकाशनं भवति ते तत्र चिह्नमपि प्रयच्छन्ति। अतः अधुना भवान् यदि भ्यमी व्याख्यां पठति अथवा अन्यां व्याख्यां पठति तर्हि लणसूत्रस्य उपरि एवं चन्द्रबिन्दुः प्रदत्तः अस्ति। अतः अधुना चिह्नमपि आगतमस्ति। तस्मात् चिह्नेनापि ज्ञातुं शक्यते। ठीक है। प्रतिज्ञानुनासिक्याः पाणिनीयाः। तर्हि लण सूत्रस्य यः आकारः अस्ति सः अनुनासिकः अस्ति। अतः उपदेशे जनुनासिक इति सूत्रेण तस्य इत्संज्ञा भवति। लणसूत्रस्य आकारस्य तस्याः इत्संज्ञायाः किं फलं? तर्हि रा प्रत्याहार सिद्धिः फलम् अस्ति। यथा आ इ उण् इत्यत्र णकारस्य इत्संज्ञा अस्ति न वा? तस्याः इत्संज्ञायाः किं फलं? तर्हि किं वक्तव्यम्? अण् प्रत्याहार सिद्धि। ऋलृक् इत्यत्र ककारस्य इत्संज्ञा भवति न वा? तस्याः इत्संज्ञायाः किं फलम्? अक् प्रत्याहार सिद्धि, इक् प्रत्याहार सिद्धि। एयोङ् इत्यत्र गकारस्य इत्संज्ञा भवति, तस्याः किं फलम्? एङ् प्रत्याहार सिद्धि। ऐ औच् इत्यत्र चकारस्य इत्संज्ञा भवति, तस्याः किं फलम्? अच् प्रत्याहार सिद्धि, एच् प्रत्याहार सिद्धि, इच् प्रत्याहार सिद्धि। एवं 14 सूत्राणि सन्ति। प्रत्येकं सूत्राणाम् अन्तिमः वर्णः इत्संज्ञकः अस्ति। व्याकरणशास्त्रे यदि संज्ञा भवति चेत् तस्याः संज्ञायाः फलम् अवश्यं वक्तव्यम्। फलविहीना संज्ञा न भवति, सर्वा अपि संज्ञा सफला भवति। अतः लणसूत्रस्य अकारस्य संज्ञा संजाता, तस्याः इत्संज्ञायाः किं फलम्? तर्हि रा प्रत्याहार सिद्धिः फलम्।
हम्म, हाँ अस्ति अस्ति किन्तु सिद्धान्तकौमुदीकारः तं स्वीकरोति मतद्वयम् अस्ति तत् एकं विरुद्ध मतम् अस्त्येव तस्मात् ये न स्वीकुर्वन्ति तेषां मतानुसारं लणसूत्रस्य अकारस्य संज्ञा न भवति किन्तु ये स्वीकुर्वन्ति तेषां मते अस्ति अधुना तत्र ग्रन्थद्वयम् अस्ति रा प्रत्याहार खण्डनं रा प्रत्याहार मण्डनं सः पृथक् विचारस्य विषयः अस्ति तस्मात् एवं सूत्राणां स्थितिः अस्ति हा य वा र ट पुनः लण् अत्र यः अकारः अस्ति तत्र पर इतः आरभ्य अकारपर्यन्तम् उभयोः संयोजनेन रा इति प्रत्याहारः भवति अस्मिन् प्रत्याहारे द्वौ वर्णौ आगच्छतः रा ला अस्य प्रत्याहारस्य एकस्मिन्नेव सूत्रे उपयोगः अस्ति उरण रपरः किं सूत्रमस्ति उरण रपरः इति सूत्रमस्ति अत्र रापदेन राला उभयोः ग्रहणं कर्तव्यं भवति तेन रपरः इत्यस्य अर्थः भवति रपरः पुनः लपरः एवं च कृष्णार्धि इत्यत्र रपर भवति तवलकारः इत्यत्र लपर भवति ये रा प्रत्याहारं न स्वीकुर्वन्ति ते अत्रैव एकं वार्तिकं पठन्ति लपरश्च उरणरपरः इति सूत्रमस्ति तत्रैव वार्तिकं स्वीकुर्वन्ति लपरश्चेति वक्तव्यम् लपरश्चेति वक्तव्यम् न कात्यायनस्य भाष्यवार्तिकमस्ति नाम तत्र विवादाः सन्ति तैः साक्षात् किमपि नोक्तं तस्मात् बहुत्र अस्माभिः कल्पना क्रियते बहुभिः आचार्यैः रा प्रत्याहारस्य कल्पना कृता बहुभिः आचार्यैः रा प्रत्याहारस्य कल्पना न कृता तेषां ये कल्पयन्ति तेषां पक्षे अपि कानिचित् प्रमाणानि सन्ति ये न कल्पयन्ति तेषां पक्षे अपि प्रमाणानि सन्ति तदेव पंक्ति अस्ति लण सूत्रस्थावरणेन सहोच्चार्यमाणो रेफः रलयोः संज्ञा रेफः रलयोः संज्ञा आ इति केषां वर्णानां अण इति केषां संज्ञा किं पाठितमासीत् मया किं पाठितमासीत् अकारादीणान्त समुदाय घटक वर्णानां संज्ञा अनिति केषां संज्ञा अणान्त अथवा अस्य इस्य पुनः उस्य अकारस्य इकारस्य उकारस्य च संज्ञा अनिति केषां संज्ञा अकारस्य इकारस्य उकारस्य अथवा अकारेकारोकाराणाम् अकारस्य इकारस्य उकारस्य च
संज्ञा। अणिति केषां संज्ञा? अकारस्य इकारस्य उकारस्य च संज्ञा। अत्र यदि भवान समासं कृत्वा पठति चेत् अकारे कारो काराणां संज्ञा। अकारे कारो काराणां संज्ञा। तथैव रा इति कस्य संज्ञा? तो रेफस्य लकारस्य च। अथवा रेफ लकारयोः समासः क्रियते चेत् रेफ लकारयोः और रलयोः। लण सूत्रस्था वर्णेन सहोच्चार्यमाणः रेफः रलयोः संज्ञा अस्ति। तस्मात् यत्रापि रा प्रत्याहारस्य व्यवहारः भविष्यति तत्र रा इत्यनेन रेफस्य लकारस्य च ग्रहणं कर्तव्यम्। अधुना एकः प्रश्नः अस्ति। अस्माभिः आदिरन्तेन सहेता इति सूत्रं पठितमस्ति। आदिरन्तेन सहेता इति सूत्रं किं वदति? अन्त्येन इता सह आदिः मध्यगानां संज्ञा भवति, पुनः स्वस्य च संज्ञा भवति। स्वस्य इति पदेन आदिवर्णस्य ग्रहणं कर्तव्यम्। अन्त्येन इता सह आदिः मध्यगानां स्वस्य च संज्ञा भवति इति अस्माभिः पठितं न वा? तर्हि यथा चत्वारि सूत्राणि सन्ति। आ इ उण् रि लृक् ए ओम ऐ औच्। अत्र एकः अच् प्रत्याहारः अस्ति। अच् अन्त्यः इत् कः अस्ति? च। आदिः कः अस्ति? अन्तेन इता सह आदिः कः अस्ति? अच्। सः अच् अकार चकारयोः मध्ये वर्णाः सन्ति। तो अकार चकारयोः मध्ये के वर्णाः सन्ति? इ उ ण रि लृ क ए ओ ङ ऐ औ। एते मध्ये सन्ति न वा? णकारः अपि मध्ये अस्ति, ककारः अपि मध्ये अस्ति, णकारः अपि मध्ये अस्ति। और स्वस्य इत्युक्ते आदि, एतेषां संज्ञा भविष्यति। तर्हि अच् प्रत्याहारे तु णकारः अपि आगच्छति, ककारः अपि आगच्छति, ङकारः अपि आगच्छति। तर्हि णकारः अपि अच् अस्ति। भवद्भिः उक्तम् अस्ति मध्ये ये वर्णाः आगच्छन्ति तेषां ग्रहणं कर्तव्यं। तर्हि अकार चकारयोः मध्ये णकारः अस्ति न वा? ककारः अस्ति न वा? ङकारः अस्ति न वा? तर्हि तेषामपि अच् इति संज्ञा स्यात्। किन्तु तथा तु न स्वीक्रियते।
तर्हि किन्तु सूत्रं तु इदमेव वदति यत् मध्ये ये वर्णाः आगच्छन्ति तेषां प्रत्याहारेण ग्रहणं भवति। तो मध्ये तु एते त्रयः वर्णाः सन्ति, तर्हि तेषां प्रत्याहारे कुतः ग्रहणं न भवति इति प्रश्नः अस्ति। अकारस्य इकारस्य ग्रहणं कृतम्, णकारस्य ग्रहणं न कृतम्, णकारस्य त्यागः कृतः, किं कारणं? तर्हि इकारस्यापि कथञ्चित् त्यागं कुर्वन्तु। इत्संज्ञक वर्णस्य प्रत्याहारे ग्रहणं कुतः न इति प्रश्नः। तर्हि इत्संज्ञक वर्णानां प्रत्याहारे ग्रहणं न कर्तव्यम् इदमपि आचार्यः एव सूचयति। यद्यपि मध्ये एते सन्ति, किन्तु यः इत्संज्ञकः भवति सः मध्ये आगच्छति चेदपि तस्य प्रत्याहारे ग्रहणं न भवति। णकारः मध्ये अस्ति किन्तु सः इत्संज्ञकः अस्ति, ककारः मध्ये अस्ति किन्तु सः इत्संज्ञकः अस्ति, ङकारः मध्ये अस्ति किन्तु सः इत्संज्ञकः अस्ति। अतः इत्संज्ञकवर्णाः यद्यै मध्ये आगच्छन्ति चेदपि तेषां प्रत्याहारे ग्रहणं न भवति। इत्संज्ञकवर्णानां प्रत्याहारे ग्रहणं न भवति। 14 सूत्राणि सन्ति। 14 सूत्रेषु 15 इत्संज्ञकवर्णाः सन्ति, 14 व्यञ्जनवर्णाः सन्ति, एकः अच् अस्ति। प्रत्याहारे कस्यापि व्यञ्जनस्य ग्रहणं नाम इत्संज्ञकवर्णस्य ग्रहणं न भवति। सः इत्संज्ञकवर्णः अच् वा भवतु हल् वा भवतु। हाँ, उच्यते उच्यते, ठीक है। तस्मात् कश्चित् पृच्छति मध्ये णकारः अस्ति, ककारः अस्ति, ङकारः अस्ति, तेषाम् अच् प्रत्याहारे ग्रहणं कुतः न? तर्हि भवद्भिः वक्तव्यं, नियमः अस्ति प्रत्याहारेषु इत्संज्ञकवर्णानां ग्रहणं न कर्तव्यम्। मूले पंक्ति अस्ति प्रत्याहारेषु इतां न ग्रहणम्, प्रत्याहारेषु इतां न ग्रहणम्। प्रत्याहारेषु इतां न ग्रहणम्। प्रत्याहारेषु इतां न ग्रहणम्। यस्य इत्संज्ञा भवति तस्य तेन प्रत्याहारस्य निर्माणं तु भवति, किन्तु तस्य प्रत्याहारे ग्रहणं न भवति। णकारेण अण् प्रत्याहारस्य सिद्धिः भविष्यति, ककारेण अक् प्रत्याहारस्य सिद्धिः भविष्यति, ङकारेण एङ् प्रत्याहारस्य सिद्धिः भविष्यति, चकारेण अच् प्रत्याहारस्य सिद्धिः भविष्यति, किन्तु कस्मिन्नपि प्रत्याहारे एतेषां ग्रहणं न भविष्यति। णकारस्य अच् प्रत्याहारे ग्रहणं न भविष्यति, ककारस्य अच् प्रत्याहारे ग्रहणं न भविष्यति, ङकारस्य अच् प्रत्याहारे ग्रहणं न भविष्यति, चकारस्यापि अच् प्रत्याहारे ग्रहणं न भविष्यति। यस्य इत्संज्ञा यस्य हलन्त इत्संज्ञा विधायकं सूत्रद्वयं पठितं। हलन्त्यं पुनः उपदेशे जनुनासिक इत्। हलन्त्यम् इति सूत्रेण वा इत्संज्ञा अस्तु, उपदेशे जनुनासिक इत् इति सूत्रेण वा इत्संज्ञा अस्तु। यस्य इत्संज्ञा अस्ति तस्य प्रत्याहारे ग्रहणं न भवति। यस्य इत्संज्ञा अस्ति तस्य प्रत्याहारे ग्रहणं न भवति। प्रत्याहारेषु इतां न ग्रहणम्। किन्तु मम कथनेन तु इदं प्रामाणिकं न भविष्यति। मया उक्तं प्रत्याहारे इतां न ग्रहणम्, अपरः वदिष्यति प्रत्याहारे इतां ग्रहणं, तर्हि मया यदुक्तं तत् प्रमाणं, तेन वा उक्तं तत् प्रमाणं। येन केनापि किमपि उच्यते चेत् तत् प्रमाणं तु न भवति। तत्र
आचार्यवचनं किमपि मानं वा अथवा किमपि प्रामाणिकं वचनं तत्र प्रमाणम् अस्ति तदेव कथनं प्रमाणं भवति। येन केनापि यत्किमपि उच्यते चेत् तत् प्रमाणं न भवति। आचार्यः लिखति प्रत्याहारेषु इतां न ग्रहणं, तर्हि किं मानं? भगवतः पाणिनेः किमपि वचनमस्ति वा? कात्यायनस्य किमपि वचनमस्ति वा? भगवतः पतञ्जलेः किमपि वचनमस्ति वा? अथवा तेषां कश्चित् प्रयोगः अस्ति वा? तर्हि वदति प्रयोगः अस्ति। आचार्यस्य प्रयोगः एव बोधयति यत् प्रत्याहारेषु इत्संज्ञकवर्णानां ग्रहणं न भवति। आचार्यस्य प्रयोगः एव किं सूचयति? प्रत्याहारेषु इत्संज्ञकवर्णानां ग्रहणं न भवति। शुद्ध्युपास्यः इति प्रयोगः अस्माभिः क्रियते। अस्य संधि विच्छेदः अस्ति शुद्धि उपास्यः। शुद्धि उपास्यः इति संधि विच्छेदः अस्ति। शुद्धि उपास्यः। इकारस्य स्थाने एको यणचि इति सूत्रेण यण् भवति, तेन इकारस्य स्थाने यकारः भवति। शुद्ध्युपास्यः इति प्रयोगः सिद्ध्यति। यण् कदा भवति? यदा अज् वर्णः परः भवेत्। अत्र पश्यन्तु, अयम् उ अच् अस्ति न वा? अच् नास्ति। अतः अचः पूर्वं यदि इ अस्ति चेत् तस्य स्थाने या भवति। अचः पूर्वं यदि उ अस्ति तर्हि तस्य स्थाने वा भवति। मध्वरिः किमस्ति? मध्वरिः। मधु अरिः। अत्र अयम् अच् अस्ति, तस्मात् पूर्वः उ अस्ति, तर्हि तस्य स्थाने वा भवति। तथैव अचः पूर्वं यदि रि अस्ति तर्हि तस्य स्थाने रा भवति। यथा धात्रंसः। किमस्ति? धात्री अंशः। तर्हि अचः पूर्वं यदि इ भवति तर्हि तस्य स्थाने या भवति। अचः पूर्वं यदि उ अस्ति तर्हि तस्य स्थाने वा भवति। अचः पूर्वं यदि रि अस्ति तर्हि तस्य स्थाने रा भवति। एवं व्यवस्था अस्ति। अग्रे सूत्रमस्ति इको यणचि। तर्हि एवं व्यवस्था अस्ति। अधुना चिन्तयन्तु, यदि इत्संज्ञक वर्णानां प्रत्याहारे ग्रहणं स्यात्, इत्संज्ञक वर्णानां यदि प्रत्याहारे ग्रहणं स्यात् तर्हि अच् प्रत्याहारे का आगमिष्यति न वा? अ इ उण् रि लृक् मध्ये एव का अस्ति? अच् प्रत्याहारे का आगमिष्यति। तर्हि यथा अकारः अच् अस्ति, इकारः अच् अस्ति, उकारः अच् अस्ति, तथैव ककारः अपि अच् स्यात्। ककारः अपि अच् स्यात्। एवं च एकः प्रयोगः अस्ति अस्मिन्नेव सूत्रे, उपदेशे जनुनासिक इत्। अनुनासिकः इति शब्दः अस्ति न वा? अनुनासिकः।
तथैव यथा सुधी उपास्यः इति आसीत् तर्हि उकारः अच् अस्ति, तस्मिन् परे एकारस्य स्थाने यकारः कृतः, तर्हि ककारः अच् अस्ति न वा? तर्हि अस्य एकारस्य स्थाने अपि यकारः स्यात्। अच् वर्णः यदि परः भवति चेत् पूर्वं यः इक् अस्ति तस्य इ अस्ति तस्य स्थाने या भवति। तर्हि यदि इत्संज्ञक वर्णानां प्रत्याहारे ग्रहणं स्यात् तर्हि ककारस्य अच् प्रत्याहारे ग्रहणं स्यात् एवं च ककारः अच् स्यात्। तथैव चिन्तयन्तु, अत्र सुधी उपास्यः अयम् अच् अस्ति, अयमपि अच् अस्ति, एतस्मात् पूर्वम् इ अस्ति, अस्य स्थाने या भवति, तर्हि अस्य स्थाने अपि या स्यात्। तर्हि अस्य स्थाने यथा अस्माभिः लिख्यते शुद्ध्युपास्यः, तर्हि अत्रापि एवमेव किमपि कृतं स्यात्। एवं किमपि इदं तु नैव स्यात्। इदं स्यात् न वा, तत्रापि अन्यत् कार्यं प्राप्तम् अस्ति, पुनः लोपः भविष्यति एवं, किन्तु अयं प्रयोगः कदापि न स्यात्। यदि प्रत्याहारे इत्संज्ञक वर्णानां ग्रहणं स्यात् तर्हि अच् प्रत्याहारे ककारस्य ग्रहणं स्यात्, ककारः अपि अच् स्यात्, ततश्च अयं प्रयोगः कदापि न स्यात्। अयं केवलम् एकः प्रयोगः नास्ति। मुखनासिका वचनोनुनासिकः, तत्रापि अनुनासिकः अस्ति। एवमेव अच् प्रत्याहारे गकारस्य ग्रहणं स्यात् न वा? आ इ उण् ऋल् ऋक् ए ओङ्। पश्यन्तु, एकं सूत्रमस्ति, एङ्गः पदान्तादति। सूत्रमस्ति न वा? एङ्गः पदान्तादति। अत्र एङ्गः इति प्रयोगः न स्यात्। एचो यवा यावः इति सूत्रं पठितमस्ति न वा? अच् परे एकारस्य स्थाने अय भवति, हरये हरे ए, तर्हि अत्र अच् अस्ति ङ, तस्मिन् परे एकारस्य स्थाने अय आदेशः स्यात्, तर्हि एङ्गः इत्यस्य स्थाने अयङ्गः इति प्रयोगः स्यात्। किन्तु एवं प्रयोगः न कृतः। तस्मात् एवं भूताः प्रयोगाः सन्ति, ते बोधयन्ति यत् प्रत्याहारेषु इत्संज्ञक वर्णानां ग्रहणं न भवति, एवं च अच् प्रत्याहारे ककारस्य णकारस्य ङकारस्य चकारस्य वा ग्रहणं न भविष्यति। अच् प्रत्याहारे केवलम आ इ उ रि लृ ए ओ ऐ औ एतेषामेव ग्रहणं भवति। ठीक है, तो वही लिख रहे हैं, प्रत्याहारे स्विताम न ग्रहणम। किं मानं? तर्हि मानं दर्शयति अनुनासिकः इत्यादि निर्देशात्। अनुनासिकः इत्यादि निर्देशात्। अनुनासिकः अयं यः प्रयोगः अस्ति, सः प्रयोगः तदा एव सम्भवति यदा प्रत्याहारे इत्संज्ञक वर्णस्य ग्रहणं न भवेत्। यदि प्रत्याहारे इत्संज्ञक वर्णस्य ग्रहणं स्यात् तर्हि कदापि अनुनासिकः इति निर्देशः न स्यात्। किन्तु अनुनासिकः इति निर्देशः अस्ति, अतः प्रत्याहारे इत्संज्ञक वर्णानां ग्रहणं न भवति। कार्यं दृष्ट्वा कारणस्य कल्पना भवति। कार्यं दृष्ट्वा यदि भवान् प्रातः उत्तिष्ठति, पुनः मार्गे सर्वत्र जलं पश्यति, तर्हि भवान् किम् अनुमिनोति यत् रात्रौ वृष्टिः अभवत् इति स्वीकुर्मः न वा? भवान् तस्मिन् काले निद्रायाम् आसीत्, अतः न दृष्टवान् यत् वृष्टिः जाता न वा, किन्तु जलं सर्वत्र जलं पश्यति चेत् यत् रात्रौ वृष्टिः सञ्जाता अस्ति। तथैव अनुनासिकः इति प्रयोगः अस्माभिः दृश्यते
आचार्येण सर्वत्र एवं भूताः अयम् एकः प्रयोगः अस्ति, एवं भूताः अनन्ताः प्रयोगाः सन्ति। ते प्रयोगाः तदानीमेव सम्भवन्ति यदा प्रत्याहारे इत्संज्ञक वर्णानां ग्रहणं न भवेत्। अतः आचार्याणां प्रयोगं दृष्ट्वा अस्माभिः कल्पना क्रियते यत् प्रत्याहारेषु इत्संज्ञक वर्णानां ग्रहणं न भवति। ठीक है। प्रत्याहारे स्वितां न ग्रहणम अनुनासिकः इत्यादि निर्देशात्। अधुना प्रत्याहारः कः अस्ति? आचार्येण कुत्रापि सूत्रेषु प्रत्याहारः इति शब्दस्य प्रयोगः न कृतः। प्रत्याहारः इति यथा गुणः, वृद्धिः, उपधा, अनुनासिकः, संयोगः, संहिता एवं तैः येषां शब्दानां प्रयोगः कृतः तेषां संज्ञानां अर्थबोधनाय सूत्राणि अपि कृतानि, किन्तु कुत्रापि प्रत्याहारः इति शब्दस्य प्रयोगः नैव कृतः। किन्तु परं व्याख्यादिग्रन्थेषु प्रत्याहारस्य प्रयोगः दृश्यते। भाष्ये अपि अस्ति प्रत्याहारेऽनुबन्धानां कथम् अजग्रहणेषु। तस्मात् प्रत्याहारो नाम कः? यथा भवद्भिः अल्पम् अल्पं व्याकरणं सर्वैः पठितं स्यात्। प्रथमा सुऔजस् इति प्रथमा इति अस्माभिः पठ्यते, किन्तु आचार्येण सुऔजस् एतेषां त्रयाणां प्रथमा इति संज्ञा न कृता, सूत्रं नास्ति। प्रथमा का अस्ति, द्वितीया का अस्ति, तृतीया का अस्ति, चतुर्थी का अस्ति, पंचमी का अस्ति, षष्ठी का अस्ति, सप्तमी का अस्ति, एतेषां व्यवहारः अस्ति। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा, कर्मणि द्वितीया, कर्तृकरणयोस्तृतीया, चतुर्थी संपदाने, अपादाने पंचमी, षष्ठी शेषे, सप्तम्यधिकरणे च, किन्तु सप्तमी का इति तदर्थं किमपि सूत्रं न कृतम्। किन्तु आचार्यात् पूर्वं यद् व्याकरणम् अस्ति तत्र ङि ओस्सुप् एतेषां सप्तमी इति संज्ञा विहिता अस्ति। तस्यैव व्यवहारः आचार्येण पाणिनिना अपि कृतः अस्ति। अतः तत् पूर्वं व्याकरणं दृष्ट्वा ज्ञातुं शक्यते। अनन्तरं व्याख्याकर्तृभिः लिखितं सुऔजस् इति प्रथमा, अमौट्सस् इति द्वितीया, टाभ्यां भिस् इति तृतीया, एवं रूपे। तथैव अच् इति शब्दस्य सिद्धिः कथं भवति तदर्थं सूत्रं कृतम्। आदिरन्तेन सहेता, अच् हल् रल् वल् इत्यादि संज्ञानां साधकं सूत्रं कृतमस्ति आदिरन्तेन सहेता, किन्तु अच् इत्यस्य प्रत्याहारः इति नाम अस्ति। तदर्थम् आचार्येण किमपि सूत्रं कृतं नास्ति। तर्हि कथं अच् इत्यस्य कृते प्रत्याहारः इति शब्दस्य प्रयोगः क्रियते इति कथं ज्ञास्यामः वयं? तस्मात् अधुना भट्टोजीदीक्षितः लिखति यद् व्याकरणे प्रत्याहारशब्देन कस्य ग्रहणं कर्तव्यं। प्रत्याहारशब्दः वेदान्ते अपि आगच्छति। प्रत्याहारसमाधि एवम् अस्ति न वा? योगसूत्रे अपि आगच्छति, साङ्ख्ये अपि आगच्छति, व्याकरणे अपि प्रत्याहारस्य प्रयोगः अस्ति। सर्वत्रैव भिन्ना भिन्ना परिभाषा अस्ति। व्याकरणे प्रत्याहार शब्देन कस्य ग्रहणं कर्तव्यं? तर्हि आदिरन्तेन सहेता इति सूत्रेण या संज्ञा कृता अस्ति तस्याः कृते एव प्रत्याहारः इति शब्दः प्रयुज्यते। अच् इति संज्ञा केन सूत्रेण कृता? आदिरन्तेन सहेता इति सूत्रेण कृता। तस्मात् अच् इत्यस्य कृते अस्माभिः
प्रत्याहारः इति वक्तुं शक्यते। हल् इति संज्ञा केन सूत्रेण कृता? तर्हि आदिरन्तेन सहेता इति सूत्रेण कृता। अतः हल् अयमपि प्रत्याहारः अस्ति। आदिरन्तेन सहेता इति सूत्रेण या संज्ञा क्रियते तस्याः कृते एव व्याकरणशास्त्रे प्रत्याहारः इति शब्दः प्रयुज्यते। ठीक है। तस्मात् यदि कश्चित् पृच्छति प्रत्याहार शब्देन कस्य ग्रहणं कर्तव्यं, तर्हि आदिरन्तेन सहेता इति सूत्रेण या संज्ञा कृता तस्याः एव प्रत्याहार शब्देन ग्रहणं कर्तव्यम्। आदिरन्तेन सहेता इति सूत्रेण अच् इति संज्ञा कृता अस्ति, तस्मात् अच् इत्यस्य अपरं नाम अस्ति प्रत्याहारः। आदिरन्तेन सहेता इति सूत्रेण इक् संज्ञा कृता, तस्मात् इक् इत्यस्य अपरं नाम अस्ति प्रत्याहारः। आदिरन्तेन सहेता इति सूत्रेण हल् संज्ञा कृता, तस्मात् हल् इत्यस्य अपरं नाम अस्ति प्रत्याहारः। तदेव लिखति आदिरन्तेन सहेता इत्येतत् सूत्रेण कृताः संज्ञाः प्रत्याहार शब्देन व्यवह्रियन्ते। तर्हि अधुना पर्यन्तम् अस्माभिः किं किं पठितं? तर्हि वर्णसमाम्नायः पठितः, 14 सूत्राणि। तत्र प्रत्येकं सूत्राणाम् अन्तिमः वर्णः व्यञ्जनवर्णः अस्ति, सः इत्संज्ञकः अस्ति। तेषाम् इत्संज्ञा केन सूत्रेण? तर्हि हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति। लण्सूत्रे यः अकारः अस्ति सः अपि इत्संज्ञकः अस्ति, तस्य इत्संज्ञा उपदेशे जनुनासिक इत् इति सूत्रेण भवति। वर्णसमाम्नाये येषां वर्णानाम् इत्संज्ञा भवति तस्याः फलम् अस्ति तस्य प्रत्याहारस्य सिद्धिः। केन वर्णेन कस्य प्रत्याहारस्य सिद्धिः भवति इति सर्वमपि तत्त्वबोधिनी टीकायां लिखितमस्ति। भवन्तः तत्र दृष्ट्वा पठितुं शक्नुवन्ति। यदि केन वर्णेन कः प्रत्याहारः भवति सर्वमपि लिखितमस्ति। पृष्ठ संख्या 3 उद्घाटयन्तु। 3 तृतीयं पत्रम्। अधः लिखन्तु, पश्यन्तु अन्तिमां पंक्तिम्। अधः आ इ उणिति अणानुबन्धो अणसंज्ञार्थः लिखितमस्ति न वा? प्राप्तं स्वामीजी? प्राप्तं? तत्रैव पश्यन्तु, एवं लिखितमस्ति अणानुबन्धो अणसंज्ञार्थः। एवमेव अग्रे पश्यन्तु, अग्रिमं पत्रं। ऋलृक् ककारः तु अक् इक् उक् संज्ञार्थः। एओं ङकारः एङ् संज्ञार्थः। अयौच चकारः अच् इच् एच् ऐच् संज्ञार्थः। एवं केन वर्णेन कति प्रत्याहाराः भवन्ति इति सर्वम् अत्रैव लिखितमस्ति। तस्मात् वर्णसमाम्नाये येषां वर्णानाम् इत्संज्ञा भवति तस्याः मुख्यं फलं किमस्ति? प्रत्याहारस्य सिद्धिः। प्रत्याहार विषये आचार्येषु परस्परं मतभेदाः सन्ति। केचन स्वीकुर्वन्ति, केचन न स्वीकुर्वन्ति। प्रयोगसिद्धौ कुत्रापि क्लेशः नास्ति। रा प्रत्याहारं स्वीकुर्वन्तु,
तदानीमपि ते एव प्रयोगाः भवन्ति। रा प्रत्याहारः न स्वीक्रियते तदानीमपि ते एव प्रयोगाः भवन्ति। किञ्चित् प्रक्रियायां भेदः भवति। पुनः हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः मध्ये अन्योन्याश्रय दोषः समागतः आसीत्। तस्य परिहारः हलन्त्यम् इति सूत्रस्य आवृत्तिं कृत्वा अस्माभिः पठितः अस्ति। तस्मात् लघुकौमुद्याम् एकवारमेव हलन्त्यम् इति सूत्रम् आगतम् अस्ति, किन्तु सिद्धान्तकौमुद्यां वारद्वयं हलन्त्यम् इति सूत्रम् आगतं। कुतः? अन्योन्याश्रयदोषः अस्ति, तस्य परिहाराय हलन्त्यम् इति सूत्रस्य भट्टोजीदीक्षितेन आवृत्तिः कृता अस्ति। ठीक है। अतः एवं वारद्वयम् अत्र यदि कश्चित् पृच्छति किमर्थं वारद्वयं लिखितं, तर्हि वक्तव्यम् अन्योन्याश्रय दोषस्य परिहाराय वारद्वयं लिखितम् अस्ति। तदनन्तरम् उपदेशशब्दः अस्ति। उपदेशशब्दः यद्यपि उपदेशः कः इति बोधयितुम् आचार्येण किमपि सूत्रं कृतं नास्ति। उपदेशशब्दस्य व्युत्पत्त्या एव उपदेशशब्दस्य अर्थः ज्ञातुं शक्यते। उपपूर्वकात् दिशि धातोः घञ् प्रत्यये कृते उपदेशशब्दः सिद्ध्यति। घञ् प्रत्ययः भावे अस्ति अथवा करणे अस्ति, अस्मिन् विषये महान् विवादः अस्ति। भट्टोजीदीक्षितः भावे घञ् प्रत्ययं स्वीकरोति। तस्मात् उपदेशः इत्यस्य अर्थः भवति आद्योच्चारणम्। उपदेशशब्देन केषां ग्रहणं कर्तव्यम् अस्ति? तत् सामान्येन एका कारिका अस्ति। धातु सूत्रगणोणादि वाक्यलिङ्गानुशासनम् आगमप्रत्ययादेशाः उपदेशाः प्रकीर्तिताः। इदम् एकं दिग्दर्शनमात्रम् अस्ति। एते एव सन्ति इति नास्ति, इतः किञ्चित् अधिकमपि सम्भवति। केषाञ्चित् अत्र परिगणनं नास्ति। तस्मात् आद्योच्चारणम् येषाम् अस्ति ते एव उपदेशाः सन्ति। ततः परम् उपदेशे जनुनासिक इति सूत्रं पठितम् अस्ति। अस्मिन् सूत्रे अनुनासिकः इति शब्दः आगच्छति। तस्मात् कः अच् अनुनासिकः अस्ति, कः अच् अनुनासिकः नास्ति, अस्मिन् विषये सन्देहाः सन्ति। तस्य सन्देहस्य निराकरणाय आचार्यः वदति प्रतिज्ञानुनासिक्याः पाणिनीयाः। पाणिनि प्रभृति प्रोक्तवर्णाः प्रतिज्ञान विषयानुनासिक्यवन्तः सन्ति। तस्मात् प्रतिज्ञानेन नाम व्यवहारेण ज्ञातुं शक्यते यत् कः वर्णः अनुनासिकः अस्ति, कः वर्णः अनुनासिकः नास्ति इति। कथं ज्ञातुं शक्यते? व्यवहारेण ज्ञातुं शक्यते। कथनेन ज्ञातुं शक्यते? परम्परया वा ज्ञातुं शक्यते। अधुना नूतनं यत् प्रकाशनं जायमानमस्ति तत्र चिह्नमपि प्रदत्तमस्ति, तस्मात् चिह्नेनापि ज्ञातुं शक्यते। लणसूत्रस्य अकारस्य संज्ञा भवति, तस्मात् तेन रा प्रत्याहारस्य सिद्धिः भवति। रा प्रत्याहारस्य च एकस्मिन्नेव सूत्रे उपयोगः अस्ति, उरण रपरः। अन्यत्र कुत्रापि रा प्रत्याहारस्य प्रयोगः नास्ति। पुनः प्रत्याहाराणां विषये एकः सन्देहः अस्ति यत् अन्तेन इतः सः यः आदिः भवति सः मध्यगानां वर्णानां संज्ञा भवति। मध्ये यत्संज्ञकाः वर्णाः अपि सन्ति, तेषां प्रत्याहारे ग्रहणं भवति न वा? अयम् एकः सन्देहः अस्ति। तस्य समाधानं ददाति आचार्यः। प्रत्याहारेषु इतां ग्रहणं न भवति। प्रमाणं किमस्ति? तर्हि आचार्यस्य प्रयोगाः एव अस्मिन् विषये प्रमाणम् अस्ति। यथा अनुनासिकः, एङ्गः पदान्तादति इत्यादिषु इत्यादयाः प्रयोगाः ये सन्ति ते अत्र प्रमाणभूताः सन्ति यत् प्रत्याहारेषु इत्संज्ञकवर्णानां ग्रहणं न भवति। अधुना अपरः एकः प्रश्नः आगच्छति यत्
आचार्येण कुत्रापि प्रत्याहारः इति शब्दस्य प्रयोगः न कृतः। प्रत्याहार संज्ञा कस्य भवति इदमपि आचार्येण कुत्रापि नोक्तं। तस्मात् प्रत्याहार शब्देन व्याकरणे कस्य ग्रहणं करिष्यामः। अतः आचार्यः भट्टोजी दीक्षितः लिखति आदिरन्तेन सहेता इति सूत्रेण या संज्ञा भवति तस्याः कृते एव व्याकरणशास्त्रे प्रत्याहार शब्दस्य व्यवहारः भवति। एवं केचन संक्षिप्ताः विषयाः अस्माभिः पठिताः सन्ति। अधुना 15 क्षणात्मकः विरामः अस्ति। जलादिकं पीत्वा आगच्छन्तु।